नमस्तस्यै स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय पूजा देवी सर्वभूतेषु भ्रान्तरूपेण संस्थिता नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु ततं तस्यै व्याप्तिदेव्यै नमो नमः। स्वाहाय शारदाय चितिरूपिण्या कृत्स्नामितव्याप्तिस्थिता जगत् नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै। स्वाहाय शारदाय ॐ नमस्तस्यै नमो नमः। स्वाहाय शारदाय स्तुता सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। स्वाहाय सर्गाय। जासा प्रतं चोद्धतदैत्यतापितै रस्माभिरीसा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो विनम्रमूर्तिभिः। स्वाहाय सर्गाय। ऋषिर्वाच। स्वाहाय सर्गाय। एवं सर्वाधियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यासोतो येषां भव्याल्पनन्दन। स्वाहाय सर्गाय। सा प्रवीतान् सुरान् शुभ्रुर्भवद्भिः स्तूयते त्रका शरीरकुशतश्च समुद्भूता भविच्छिवा। स्वाहाय सर्गाय। स्तोत्रमभितत् क्रियते सुखदैतनिराकृतैः देवैः समेतैः समरेण संभ्रेण पराजितैः। स्वाहाय सर्गाय। शरीरकुशास्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु लोकेषु मीयते। स्वाहाय सर्गाय। तस्यां तु वृत्स्ना वृत्सापि पार्वती कालिकेति समाख्याता हिमाचलतदाश्रया। स्वाहाय सर्गाय। ततोऽम्बिकां परमरूपं बिभ्राणं सुमनोहरं तदर्श चन्द्रोमुण्डश्च भृत्यौ शुम्भनिशुम्भयोः। स्वाहाय सर्गाय। अभ्यावसंहाय चख्याता देव सुमनोहरा काव्यास्ते स्त्रीमहाराज भासयन्ति हिमाचलम्। स्वाहाय सर्गाय। दैवताग्रकुचितरूपं दृष्टं केनचिदुत्तमं जयतां काव्यसो देवी गृह्यतां चासुरेश्वर। स्वाहाय सर्गाय। स्थिरतरमतिचारवर्गे द्योतयन्ति दिशस्पृशा साधुष्कदैतेन्द्रतं भवान् द्रष्टुमर्हति। स्वाहाय सर्गाय। जानि रत्नानि मणयो गजास्वादीनि वै प्रभो लोके तु समस्तानि साम्प्रतं भान्ति ते गृहे। स्वाहाय सर्गाय। ओमैरावतः समानीतो वज्ररत्नं पुरन्दरात् पारिजाततरुस्नायं दधे वृक्षैः सर्वाह्यः। स्वाहाय सर्गाय। विमानहंससंयुक्तमेतत्तिष्ठन्ति लिङ्गणे रत्नभूतमिहानीतं ददासि दिवेतसद्भुतम्। स्वाहाय सर्गाय। धीरे समहापद्मः समानीतो धनेश्वरात् किञ्जलगिरिगुरो च त्रिमालमम्लानपङ्कजा। स्वाहाय सर्गाय। चक्रं देवारुणमुखेः काञ्चनस्रावितिष्ठति तथा एव स्यन्दनवरो यः पुरासित प्रजापतेः। स्वाहाय सर्गाय। मृत्युक्रान्तिदा नाम सत्सरीसत्प्रियाहुता पाशसल्लराजस्य भ्रातुस्तव परिग्रहे। स्वाहाय सर्गाय। निशुम्भस्य समस्तारत्र जातयः बह्निरविदोतु विहङ्गग्निशौचे च वाससि। स्वाहाय सर्गाय। एवं दयितन्द्ररत्नानि मम समस्त्यान्यहुतानि ते स्थिरत्वकेशाकल्याणि प्रियां तस्मान्न गृह्यते। स्वाहाय सर्गाय। ऋषिर्वाच। स्वाहाय सर्गाय। संयते वचः संवासदा चन्द्रमुण्डयोः प्रेषयामास सुग्रीवं दूतं दिव्या महासुरम्। स्वाहाय सर्गाय। विचेतितभगवया सा गत्वा वचनं मम तथा चाभिसंसृत्यथा कार्यं त्वया लघु। स्वाहाय सर्गाय। स तत्र गत्वा यत्रास्ते सैतते शिरसोभने सा देवी ततः प्राह चक्षुरं मधुरया गिरा। स्वाहाय सर्गाय। दूत उवाच। स्वाहाय सर्गाय। देवदैत्येश्वरः सोमास्तलोके परमेश्वरः दूतोः प्रसिदस्येन सकाशविहारतः। स्वाहाय सर्गाय। अव्यहतान्य सर्वासु च सदादिवजोनिषु निर्जिताखिलदैत्यानि सतताः सुरस्वतः। स्वाहाय सर्गाय। मम त्रिलोक्यमखिलं मम दैवावसानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक्। स्वाहाय सर्गाय। त्रैलोक्ये वररत्नानि मम वश्यन्यशेषतः तथैव गजरत्नं च हत्वा देवेन्द्रवाहनम्। स्वाहाय सर्गाय। क्षीरोदमतमद्भूतमस्वरत्नं ममामरैः उच्चैः स्रवस्सं किं प्रणिपत्य समर्पितम्। स्वाहाय सर्गाय। यानि सन्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि वच्येव शोभने। स्वाहाय सर्गाय। स्थिरत्रभूतं त्वां देवी लोके मन्यामहे वयं सत्त्वमस्मानुमागच्छतु रत्नभुजो वयम्। स्वाहाय सर्गाय। मानुषं पापि विक्रमं। भजध्वं चञ्चलापाङ्गे रत्नभूता शिवं यतः। स्वाहायं शारदाय। परमैश्वर्यमतुलं प्राप्स्यसे मतपरिग्रहात् यतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। स्वाहायं शारदाय। ॐ ऋषिरुवाच। स्वाहायं शारदाय। विदग्धा शारदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा चैदं धर्जति जगत्।